हरि ओं निधन्वते नमः। निधाम्बादिगाय नमः। उदयाय नमः। उदलिंगाय नमः। हिरण्याय नमः। हिरण्यलिंगाय नमः। सुवर्णाय नमः। सुवर्णलिंगाय नमः। दिव्याय नमः। दिव्यलिंगाय नमः। भवाय नमः। भवलिंगाय नमः। सर्वाय नमः। सर्वलिंगाय नमः। शिवाय नमः। शिवलिंगाय नमः। ज्वलाय नमः। ज्वललिंगाय नमः। आत्माय नमः। आत्मलिंगाय नमः। परमाय नमः। परमलिंगाय नमः। एतदोमस्य सूर्यस्य सर्वलिंगं स्थापयति। पाणिमन्त्रं पवित्रं सद्यो जातं प्रपद्यामि। सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्व मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः। श्रेष्ठाय नमो रुद्राय नमः। कालाय नमः। कलविकरणाय नमो। बलविकरणाय नमो। बलाय नमो। बलप्रमथनाय नमः। सर्वभूतदमनाय नमो। मनोन्मनाय नमः। अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वदर्भेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। सर्वो वै रुद्रा स्तमै रुद्राय नमो अस्तु। पुरुषो मे रुद्राश नमो नमो नमः। विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं चायतः। सर्वो होच रुद्रा तस्मै रुद्राय नमो अस्तु। कत्राय प्रचेतसे मे दुष्टमाय तव्यसे। वोचेम सर्गं हृदि सर्वे होश रुद्रः तस्मै रुद्राय नमो अस्तु। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव वन्दन मृत्योर्मुक्षीयमामृतात्।